योग्यविचारेण भक्तियोगेन सेवते सगुणसमन्वितैतान् ब्रह्मपूजाय कल्पते ब्रह्मणो हि प्रतिष्ठापम् अमृतस्याव्ययस्य च शाश्वतस्य सधर्मस्य सुखस्यैकान्तिकस्य च। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। प्राणपुरुषोत्तमप्राप्तियोगो नाम पञ्चदशोऽध्यायः। श्रीभगवानुवाच पूर्वमूलमदशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य वर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृता तस्य शाखा गुणप्रवृत्ता विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुवर्तीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् पदा न निवर्तन्ति भूयः तमेव साध्यं पुरुषं प्रपद्ये यतः प्रस्तुता पुराणी निर्माणमोहादिसङ्गदोषा अध्यात्मविद्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढा पदमव्ययं तत् न तद्भाषयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते पुत्रामन्तं स्थिरं वापि कुञ्जानं वा गुणान्वितं विमूढानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यदन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवसितं यदन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भाषयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धिमामकम् मामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि सौष्ठवी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके चरचाचर एव च चर सर्वाणि भूतानि गूढस्थोषर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेतुलानुतः यो लोकत्रयमाविश्य विवर्तव्यय ईश्वरः यस्माच्चरमनियोगम् अचरादपिचोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेव सम्मूढः जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इमे गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतस्य भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः।
सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं तपश्च यज्ञश्च स्वाध्यायः समहार्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरविष्णुः दया भूतेष्वलोलुत्वम् मार्दवम् प्रीतशाफलम् तेजः समाधृतिः सौषम् अत्रोगोणादिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पो विमानश्च क्रोधपारुष्यमेव च अज्ञानं साविदातस्य पार्थसम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबद्धायासुरी मता मासु सम्पदं दैवीम् अभिजातोऽसि पाण्डव त्वं भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरसक्रोधः आसुरं पार्थ मे शृणु प्रकृतिर्च निवृत्तिश्च जनानां न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगदाहुरणीश्वरम् अपरस्परसम्भूतं किमन्यत्कामहैतुकम् एतादृश्यमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवत्युग्रकर्माणः क्षयाय जगदोहिताः काममाश्रित्य दुष्पूरं लम्बमानमदान्विताः मोहाद्रिहित्वा सत्कराः प्रबध्यते सुचिन्तिताः चिन्तामणिमेयां च हृदयां तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशसहैर्बन्धाः कामक्रोधपरायणाः ईगन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमभिमे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽपि धनवानस्मि मोढ्योऽस्ति सदृशो मया यस्य दास्यामि मोदिष्य विद्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताकामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितासक्ता धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारफलं दर्पं कामं क्रोधं च संश्रिताः मामात्मकललीलेषु प्रतिशतोऽप्यसूयकाः नारकं जीवशतक्रूरां संसारेषु नराधमान् शिवान् यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीयोनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् ये दैर्विमुखकौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनश्रेयः ततो याति परां गतिम् यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ॐ तत्सत्। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवसुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। दत्तात्रेयविभागयोगो नाम सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच
स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यश्रद्धः स एव सः यजते सात्विका देवान् यच्च रक्षांसि राजसाः प्रेतान् भूतगणां चार्ये यजते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागफलान्विताः कर्षयन्तः शरीरस्थं भोगग्राममचेतसः मांसैवान्तशरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः यस्यास्निग्धाशिरासृजा आहारसापितप्रियाः कट्वंशगमनाकृष्ण कृष्णरुषविधानिनः आहारराजसश्रेष्ठा दुःखशोकमयप्रदाः यादयामं कदरसं भूतिपर्युषितं च यत् उच्छिष्टमभिसामेन्यं भोजनं तामसप्रियम् अबलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो ययुज्यते यष्टव्यमेवेति मनः समादाय स सात्विकः अभिसन्धाय तु फलं सम्पादः चैव यत् युज्यते भरतश्रेष्ठ तं